नमो नमः। रामस्तुतिः प्रस्तूयते। रामं लक्ष्मण पूर्वजं रघुवरं सीतापते सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधि विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणादि वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणादिं अहं लक्ष्मणपूर्वजं रामं भ्रातुः लक्ष्मणस्य जन्म यस्य पूर्वमेव अभवत् स श्रीरामः। अर्थात् श्रीरामस्य जन्म लक्ष्मणात् पूर्वमेव अभवत्। एतादृशं लक्ष्मणपूर्वजं रामम् अहं वन्दे रघुवरं रघुवंशे वरं श्रेष्ठं यः तमेव रामचन्द्रं वन्दे सीतापतिं सीतायाः पतिं रामचन्द्रं वन्दे सुन्दरं कृष्णजगत्सु सर्वेषु रमणीयः रामचन्द्रः अस्ति तमेव सर्वसुन्दरं रामचन्द्रं अहं वन्दे काकुत्स्थं यः काकुत्स्थकुलनन्दनः अस्ति एकस्य विख्यातस्य वंशस्य यः समुद्भवः अस्ति एतादृशं काकुत्स्थं रामचन्द्रम् अहं नौमि। करुणार्णवं करुणासागरस्य यः आगारः अस्ति करुणार्णवं यस्य हृदये करुणायाः परिपूर्णता प्राप्यते यत्र करुणा सम्पूर्णा अस्ति पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेव अवशिष्यते। करुणादानेन यस्य करुणायाः कदापि न्यूनता न भवति यः करुणा सम्पूर्णः अस्ति यः करुणासागरसदृशः अस्ति एतादृशं रामचन्द्रं अहं नौमि।
गुणनिधिं गुणानां सकलसुगुणानां यनिधानं यनिधिस्वरूपः अस्ति तमेव रामचन्द्रं नौमि। विप्रप्रियं विप्राणाम् अतीव प्रियाय अस्ति य विप्राणां कृते सर्वं कार्यं करोति। विप्रान् प्रति यस्य मनसि सम्मानभावः अस्ति एतादृशः विप्रप्रियं रामचन्द्रम् अहं नमामि। धार्मिकं विभिन्नधर्माणां मौलिकतत्त्वं यस्य व्यवहारे प्रयुक्तं भवति यः धार्मिकाणां वरः यः विभिन्नधर्मशास्त्राणां पारदर्शितां प्राप्तवान् यः विभिन्नधर्मनिष्णातः एतादृशं विभिन्नधर्मनिष्णातं श्रीरामचन्द्रम् अहं भजामि। राजेन्द्रं राजानाम् इन्द्रः राजेषु राजसु यः इन्द्रसदृशः यस्य समान राजा कुत्रापि नास्ति यः राजसु श्रेष्ठः एतादृशं श्रेष्ठं राजानम् अहं नौमि। सत्यसन्धं सत्येन यः सर्वदा यः सत्यं सर्वदा अनुपालयति सत्येन सह यस्य सन्धिः न भवति अर्थात् सत्येन सह यस्य अविनाभावः सम्बन्धः अस्ति एतादृशं सत्यसन्धं रामचन्द्रम् अहं नमामि। रामचन्द्रः कदापि सत्यात् न प्रमदितवान्। सत्यं तस्य जीवनस्य धनस्वरूपं गौरवसदृशम् अस्ति आसीत्। स कदापि धर्मात् न प्रवर्तते स्म सत्यात् न प्रवर्तते स्म स सत्यसन्धः आसीत्। दशरथनयनं दशरथतनयं स दशरथस्य तनयेषु श्रेष्ठं ज्येष्ठं वरिष्ठम् आसीत्। दशरथतनयम् अहं नौमि। श्यामलं श्यामलवर्णयुक्तं महाकर्षकं सौन्दर्यमयं रमणीयं श्रीरामचन्द्रम् अहं नौमि। शान्तमूर्तिः शान्तामूर्तिः यस्य तं स्वभावेन अतीव सन्त शीलस्वभावं रामचन्द्रम् अहं नौमि। वन्दे लोकाभिरामं श्रीरामचन्द्रः एतादृशः सुन्दरवान् अस्ति रूपवान् अस्ति गुणवान् अस्ति। अभिरामः सुन्दरमयः अस्ति सुन्दरः अस्ति। लोकेषु एतादृशः सुन्दरः पुरुषः पुरुषोत्तमः न प्राप्यते। अतः एतादृशं लोकाभिरामः रामचन्द्रः सर्वे प्रणम्यते। रघुवंशतिलकं रघुवंशस्य य गौरवसदृशः वर्तते य राघवः यः श्रेष्ठराघवः यः रावणारिः येन रावणः हतः एतादृशः गौरवमयः रामचन्द्रः रघुवंशस्य तिलकः रामचन्द्रः रघुकुलतिलकः रामचन्द्रः अस्माकं नमस्यः अस्ति। अहं वयं सर्वे एव एतादृशं रामचन्द्रं नमामः गृणामः स समेषां कृते कल्याणकारी भवतु। सर्वेभ्यः आशीः प्रदाय सर्वान् सकुशले एव स्थातुम् आशीः प्रयच्छति इति प्रार्थना। नमो नमः।